विनोक्तिश्चेत् विना किंचित् प्रस्तुतं हीनमुच्यते। विद्या हृद्यापि सा अवद्या विना विनय संपदम्। अत्यन्तं समीचीनं। ज्ञातं वा पद्मावती? सर्वत्र इदानीं न ज्ञातम्। नैव। यतः अस्य श्लोकस्य यत्र कुत्रापि उपन्यासे अर्थात प्रवचन प्रसंगे उपयोक्तुं शक्यते। अत्र किमुच्यते? विनोक्तिः अलङ्कारः नाम प्रस्तुतं भवति उपमेयः, अप्रस्तुतं भवति उपमानम्। एवञ्च किञ्चित् विना प्रस्तुतं, प्रस्तुतं नाम उपमेयः, तत्र प्रस्तुतम् उपमेयम् अर्थात वर्ण्यम्। उपमानम् इत्यस्य अवर्ण्यम् इति उच्यते। एवञ्च प्रस्तुतं वर्ण्यं वस्तु यद्वर्तते तत् हीनं किञ्चित् निकृष्टं वर्तते इति यदि उच्यते। कदा? किञ्चित् विना। किञ्चित् अत्र नास्ति, अतः एतद्वस्तु निकृष्टं वर्तते इति कारणपुरस्सरं यदि वस्तुनः निकृष्टत्वं बोध्यते तर्हि विनोक्तिः अलङ्कारः। ज्ञातं वा? इदानीं काचित् स्त्री वर्तते। स्त्रियं वर्णयामः, तदानीं किमुच्यते? सुन्दरी न इति उच्यते। परन्तु सुन्दरी न इति कुतः उच्यते? किञ्चित् विना अस्यां सौन्दर्यं नास्ति इति वक्तव्यं भवति। एवं चेत् तदानीं विनोक्तिः अलङ्कारः भवति। तत्र लावण्यं नास्ति, तस्यां लावण्यं नास्ति, अतः लावण्येन विना तस्यां सौन्दर्यं नास्ति इति यदि किञ्चित् विना यदि वर्ण्यते तर्हि विनोक्त्यः अलङ्कारः भवति। इदानीम् अत्र उच्यते, पश्यतु, अत्रापि विद्या वर्तते। कस्मिंश्चित् पुरुषे अथवा ललनायां विद्या वर्तते। सा हृद्या मनोहरा समीचीनतया सः पुरुषः विद्यां प्राप्तवान्, अतीव विद्यावान् वर्तते। परन्तु तस्मिन् पुरुषे विनयः नास्ति, विनयः नास्ति। एवञ्च विनयसम्पदं विना सा विद्या हृद्यापि, तस्मिन् पुरुषे विद्या वर्तते, अतीव पंडितः सः, परन्तु किंचिदपि विनयः नास्ति। अतः सा विद्या, तस्मिन् पुरुषे या विद्या वर्तते सा विद्या अवद्या, दुष्टा भवति। कुतः? विनयः नास्ति। यदि विनयः न भवति तर्हि विनयः यदि न भवति तर्हि तस्मिन् पुरुषे विद्या विद्यते, अथापि विनयाभावात् तस्याः विद्यायाः पूर्णरूपेण उपयोगः न भवति। अतः तदेव उच्यते विद्या हृद्यापि सा अवद्या।
विद्या यद्यपि हृद्या मनोहरा भवति परन्तु विनयः नास्ति इति दृष्ट्या विनयसम्पदं विना सा विद्या अवद्या भवति दुष्टा भवति इति उदाहरणं दत्तम्। एवञ्च किञ्चिद्विना प्रस्तुतं हीनमुच्यते इति उक्तं। किञ्चिद्विना अत्र किं विना विनयसमृद्धिं विना प्रस्तुतस्य विद्यायाः हीनत्वोक्तिः वर्तते। इयं किन्तु विद्या आचार्य अस्मिन् उदाहरणे उपमान उपमेय कुत्र अस्ति? प्रस्तुतं नैव, इदानीं प्रस्तुतं किं, वर्ण्यं किं वस्तु, विद्या विद्या इति उच्यते। यत् प्रस्तुतं वर्तते विद्या, तस्य इदानीं तस्याः विद्यायाः हीनत्वम् इदानीम् उच्यते। कारणं किम्? एतद्विना विनयसम्पदं विना इयं विद्या, यद्यपि विद्या हृद्या भवति, मनोहरा भवति, परन्तु विद्या वर्तते तस्मिन् पुरुषे, परन्तु तस्मिन् पुरुषे विनयः नास्ति। अतः विनयाख्यसम्पदं विना विद्या हृद्यापि सा अवद्या भवति, दुष्टा भवति इति अत्र उपमेयस्य उपमानस्य अन्वेषणं मास्तु। वर्ण्यं यद्भवति तदुपमेयम् इति उच्यते, तावदेव। अत्र उपमानं कः इति अत्र गवेषणं मास्तु, तस्य आवश्यकता नास्ति। एवञ्च विद्या हृद्यापि सा अवद्या भवति, अर्थात् दुष्टा भवति, विनयसम्पदं विना इति उक्तम्। एवञ्च प्रस्तुतस्य विद्यायाः हीनत्वोक्तिः अत्र वर्तते। कुतः हीनत्वं? विनयसमृद्धिं विना विनयः नास्ति। अतः यद्यपि तस्मिन् पुरुषे विद्या वर्तते, परन्तु सा विद्या हृद्या न भवति, मनोहरा न भवति, दुष्टा भवति इति अत्र उक्तम्। एवञ्च विनोक्तिः द्विविधा वर्तते। तत्र इयम् आद्या विनियोक्तिः। आद्या विनोक्तिः अत्र उक्तम्। Where the subject of the context, अर्थात् प्रस्तुतम्, is described to be defective owing to the absence of something. Yes, it is to be defective. Avadya bhavati. Kutaha? Owing to the absence of something. The figure is called Vinokti Alankara. Learning, that is Vidya, though it is very charming, is faulty without modesty. No, this is the example. Here the plastuta varnyam kim, learning. No, it is described as defective in the absence of modesty, and hence Vinokti Alankara. अस्याः एव अपरम् उदाहरणम् एवं वर्तते। यश्च रामं न पश्येत् यञ्च रामो न पश्यति निन्दितः स भवेल्लोके स्वात्माप्येनं विगर्हते। रामायणे अयं श्लोकः वर्तते। अयोध्यायां नगर्यां यः रामं न पश्यति, यं पुरुषं रामः न पश्यति, सः पुरुषः अयोध्यानगरे निन्दितः आसीत्। ज्ञातं वा? सः अयोध्यानगरे निन्दितः। कुतः? सः नगरे बहिष्कृतः सर्वैः। तेन साकं सम्भाषणादिकं न कुर्वन्ति स्म। कुतः? भवता साकम् अस्माकं सम्भाषणं नास्ति। कुतः? भवान् रामं न दृष्टवान्, अथवा रामः भवन्तं न दृष्टवान्। एवञ्च भवान् रामस्य दर्शनविषयः न भवान्, अपि च
भवान् पुनः रामं न दृष्टवान् एतावत्पर्यन्तम्, अतः भवता साकम् अस्माकं स्नेहः नास्ति इति सः सर्वैरपि पुरुषः दूरीकृतः। ज्ञातं वा? तदेव उच्यते, यश्च रामं न पश्येत्तु, यः पुरुषः रामं न पश्यति, यञ्च रामो न पश्यति, यं पुरुषं रामः कदापि न दृष्टवान्, निन्दितः स भवेल्लोके। लोके सः निन्दाविषयः भवति, निन्दितः भवति। स्वात्माप्येनं विगर्हते, न केवलम् अन्यैः सः निन्दितः, किन्तु तस्य यन्मनः वर्तते, मनः अपि, तस्यैव मनः अपि तं पुरुषं तिरस्करोति। तदेव उच्यते, रामदर्शनेन विना पुरुषः निन्दितो भवति इत्यर्थः। एवञ्च रामदर्शनम् अप्राप्तवतः अत्र हीनत्वम् उच्यते। ज्ञातं वा? अत्र रामदर्शनं प्रस्तुत कः न प्रस्तुत अस्मिन् उदाहरणे? पुरुषः, यः कोऽपि पुरुषः, पुरुषः। एवं अहं सः पुरुषः रामदर्शनं न प्राप्तवान्, अहं अतः यश्च रामदर्शनम् अप्राप्तवतः पुरुषस्य अत्र हीनत्वं कथितम्। यश्च रामं न पश्येत्तु, यञ्च रामो न पश्यति, निन्दितः स भवेल्लोके, स्वात्माप्येनं विगर्हते इति उक्तं। परन्तु अत्र विना शब्दः नैव प्रयुक्तः। रामदर्शनेन विना सः निन्दितः इति विना शब्दस्य प्रयोगेन विनापि अत्र विनोक्तिः अलङ्कारः वर्तते। एवञ्च विनोक्तिः द्विविधा। विना इति शब्दकथनपूर्वकं यत्र अलङ्कारः उपवर्ण्यते तत्र विनोक्तिः अलङ्कारः। विना इति शब्दं विना, परन्तु यदि सः अर्थः यदि अत्र आगच्छति तर्हि तत्रापि विनोक्तिः अलङ्कारः इति उच्यते। अतः द्वितीयम् इदानीम् अत्र उदाहरणम् उक्तम्। एवमपि वक्तुं शक्यते, अथवा द्वितीया विनोक्तिः अन्यरीत्या द्वितीया विनोक्तिः अत्र उच्यते। तच्चेत् किञ्चित् विना रम्यं विनोक्तिः सापि कथ्यते। किञ्चित् विना दुष्टम् इति केवलं कथनं न, किञ्चित् विना रम्यं वर्तते इति यदि उपवर्ण्यते तर्हि तत्रापि विनोक्तिः अलङ्कारः। तदेव उच्यते, तच्चेत् किञ्चित् विना रम्यं, इदं वस्तु रम्यं वर्तते। कुतः? अत्र कलङ्कः नास्ति। एवञ्च कलङ्केन विना मुखचन्द्रः अत्यन्तं सुन्दरः इति यदि उच्यते तर्हि, एवञ्च मुखचन्द्रस्य सौन्दर्यं वर्तते इति तत्र उपवर्णितम् अस्माभिः। किञ्चित् विना, कलङ्केन विना इति उक्तम्। अतः अत्रापि विनोक्तिः अलङ्कारः। एवञ्च किञ्चित् विना इदं वस्तु दुष्टम् इत्येव वर्णनीयम् इति नियमो नास्ति। किञ्चित् विना इदं वस्तु सुन्दरम् इति यदि उपवर्ण्यते तत्रापि विनोक्तिः अलङ्कारः भवति। तदेव उच्यते, विना खलैर्विभात्येष राजेन्द्र भवतः सभा। हे राजेन्द्र, भवतः सभा, भवतः या इयं सभा वर्तते सा सभा विभाति, अत्यन्तं प्रकाशते। खलैर्विना, दुष्टैर्विना, दुष्टजनाः, एवं खलजनाः दुष्टजनाः अत्र तव सभायां न सन्ति, अतः भवतः इयं सभा अत्यन्तं सुन्दरी वर्तते इति उक्तम्। तदेव तत्शब्देन अत्र प्रस्तुतं परामर्श्यते। तत् प्रस्तुतं किञ्चित् विना
रम्यं सुंदरं चेत् सापि विनोक्तिः इति कथ्यते। विनोक्तिः अलङ्कारः भवति। हे राजेन्द्र, भवतः सभा खलैर्विना अर्थात् दुर्जनैः विना विभाति, अत्यन्तं प्रकाशते। अत्र सभायाः खलसम्पर्कं विना रम्यत्ववर्णनात् द्वितीया विनोक्तिः अलङ्कारः इति अत्रापि वक्तुं शक्यते। Where the subject of the context is described as attractive, not only that the subject is defective. The subject here, that subject is attractive by the absence of something. No, it is another type of Vinokti Alankara. O king, this assembly of yours shines by the absence of wicked men. No, it is the example one. Here the subject of the context, Sabha, it is said to be benefits become attractive, this Sabha, by the absence of bad men. And hence, this is an example of the second variety of Vinokti Alankara. That's we understand. Okay? Yes. अपरम् उदाहरणम् आविर्भूते शशिनि तमसा मुच्यमानेव रात्रिः आविर्भूते शशिनि तमसा मुच्यमानेव रात्रिः वृत्तं किम् अत्र छन्दः आविर्भूते शशिनि तमसा मुच्यमानेव रात्रिः नैशस्यार्चिर्उतभुजैव छिन्नभूयिष्टधूमा मोहेनान्तर्वरतनुरियं लक्ष्यते मुक्तकल्पा गङ्गारोदपतनकलुषा गृह्णदीव प्रसादम् मृब्नैर्यानान्तर्गेण त्रिमुनियतियुता स्रग्धरा कीर्तितेयम् रब्नैर्यानान्तरेण बोन्दो त्रिदशमनियुता कश्चित्कान्त विरहगुरुणा स्वाधिकारात् प्रमत्तः मन्दाक्रान्त जलधिषडगैर्बहुनतौ तद्गुरु चेत् मन्दाक्रान्त ज्ञातं वा मन्दाक्रान्त जलधिषडगैर्बहुनतौ तद्गुरु चेत् 17 अक्षराणि 17 अक्षराणि सन्ति मन्दाक्रान्त कश्चित्कान्त विरहगुरुणा स्वाधिकारात् प्रमत्तः मेघदूतस्य श्लोकः प्रथमश्लोकः कश्चित्कान्त विरहगुरुणा स्वाधिकारात् प्रमत्तः शापेन स्तङ्गमितमहिमा वर्षभोग्येन भर्तुः यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छाया तरुषु वसतिं रामगिर्याश्रमेषु आविर्भूते शशिनि तमसा मुच्यमानेव रात्रिः नैशस्यार्चिर्हुतभुजैव छिन्नभूयिष्टधूमा मोहेनान्तर्वरतनुरियं लक्ष्यते मुक्तकल्प गङ्गारोदपतनकलुषा गृह्णदीव प्रसादम् अत्र उच्यते आविर्भूते शशिनि इयं रात्रिः अत्र उपवर्ण्यते द सब्जेक्ट इज हियर रात्रि नाइट ओके दट तम रात्रिः आविर्भूते शशिनि यदा चन्द्रः रात्रौ आगच्छति तदानीं तमसा मुच्यमाना इव इयं रात्रिः किं भवति अत्यन्तं सुन्दरी वर्तते इयं रात्रिः अत्र तमसा विना रात्रेः शोभा वर्तते
धूमेन विना हुतभुजः तथैव नैशस्यार्चिर्हुतभुज इव छिन्नभूयिष्ठधूमा छिन्नभूयिष्ठधूमा अत्यन्तं धूमः यदि भवति तर्हि वह्निः नैव प्रकाशते। छिन्नभूयिष्ठधूमा अर्थात् बहुधूमः अत्र छिन्नः नष्टः धूमः अत्यधिकतया नास्ति। अतः छिन्नभूयिष्ठधूमा अर्थात् बहुधूमेन विना अर्चिः हुतभुजः नैशस्य अर्चिः न अर्चिः हुतभुजः इव हुतभुजः धूमेन विना हुतभुजौ हुतभुजः हुतभुजः अर्चिः हुतभुजः अर्थात् अग्नेः अर्चिः कान्तिः अत्यन्तं सुन्दरी भवति। अनन्तरं मोहेनान्तर्वरतनुरियं लक्ष्यते मुक्तकल्पा तन्वी वर्तते काचित् सुन्दरी वर्तते मुक्तकल्पा तनुः इयं मोहेन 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 अन्तर्वरतनुरियं लक्ष्यते मुक्तकल्पा। अत्र मोहेन विना मोहः नास्ति। अतः मोहेन विना इयं तन्वी अत्यन्तं सुन्दरी मुक्तकल्पा भासते। मोहेन विना इयं तन्वी मुक्तकल्पा भासते इति अत्र वर्णनं कृतम्। अनन्तरं गंगा अपि गंगा वर्तते गंगानदी वर्तते अत्यन्तं रम्या भवति कदा कालुष्येन विना। यदि कालुष्यं भवति गंगायां तर्हि गंगा रम्या न भवति। गंगा रोदः पतनकलुषा गृह्णतीव प्रसादम्। रोदः पतनकलुषा रोदः अर्थात् तत्र तटः तत्र तटे विद्यमानस्य वस्तुनः अन्तःपतनात् गंगा प्रसादं गृह्णति वा अर्थात् कालुष्यरहिता भवति। प्रसादं नाम रम्यता तत्र रम्यतां सा गंगा इदानीं गृहीता गृह्णतीव प्रसादम्। गृह्णतीव भासते इति उक्तम्। अर्थात् यद्यपि किं सञ्जातं यदा वर्षाकालः भवति तदानीं प्रवाहः अत्यन्तं भवति। तेन किं भवति रोदसः पतनं भवति। अर्थात् तटे विद्यमानानां वस्तूनां मृदादीनां समेषां वस्तूनां तत्र गंगायां पतनं भवति। तेन किं भवति गंगायां कालुष्यं भवति। किञ्चित् कालानन्तरं किं भवति तत्सर्वम् अन्यत्र गच्छति। अतः प्रसन्नता दृश्यते गंगायाम् इति उच्यते। एवञ्च कालुष्यं यदि न भवति तर्हि गंगा शुभ्रा रम्या प्रसन्ना भवति इति उक्तम्। अर्थात् एवञ्च अत्र किञ्चित् विना रम्यत्वस्य वर्णनात् अत्र विनोक्तिः अलङ्कारः। तद्वदेव तमसामुच्यमानेव इयं रात्रिः अर्थात् अंधकारेण अंधकारं विहाय इदानीम् अंधकारेण विना इयं रात्रिः चन्द्रेण अत्यन्तं सुन्दरी वर्तते अत्यन्तं शोभमाना वर्तते इति उक्तम्।
अतः किंचित् विना the subject of the context is described here as attractive by the absence of something. In the first sentence, in the absence of something, that is tamasa mucchamaneva, without andhakara. And in the second, naishasya archihi utabujaha chinna bhuishto duma, without duma. Yes. And in the third sentence, mohena vina. Mohena vina iyam varatanuhu sundara shariravati iyam kanya muktakalpa vartate. Muktakalpa, mukta sadrisha iti vartate. Kada mohena vina. यदि मोहः भवति तस्यां तर्हि दोषभूयिष्ठा भवति. अतः दोषेण विना, मोहाख्य दोषेण विना इयं वरतनुः इयं कन्या मुक्तकल्पा भवति. अर्थात् मुक्तामणिः इव इयं कन्या रम्या सुंदरी भवति इति उच्यते. मुक्तकल्प इत्यस्य कल्पप् इति प्रत्ययः ज्ञातं वा? मुक्तकल्प कल्पप् प्रत्ययः ईषदर्थे कल्पप् प्रत्ययः कल्पा इति उच्यते. एवञ्च विनोक्तिः अलङ्कारः इदानीं समाप्तः. अनन्तरं प्रधान अलङ्कारः समासोक्ति अलङ्कारः. समासोक्तिः सर्वत्र उपयुज्यते. समासोक्तिः परिस्फूर्तिः प्रस्तुते अप्रस्तुतस्य चेत् इति अनन्तरम् उपवर्ण्यते. हरये नमः. श्रीकृष्णार्पणमस्तु.